नाभाङ्कटाक्षैररिकुल भयदां मौळी वर्धन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैः रुद्वहन्ती त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामयी। ॐ ऋषिर्वाच शक्रादय सुरगणा निहति अति वीर्ये तस्मिन् दुरात्मनि सुरारि बले च देव्या तां तुष्टुभुः प्रणति नम्र शिरधरांसा वाग्विप्रहर्ष पुलकत गमचारु देहा देव्या जया ततमिदं जगदात्म शक्त्या निशेष देवगण शक्ति समूह मुत्या तामम्बिकामखिल देव महर्षि पूज्यां भक्त्यानतः स्म विदधातु शुभानि सान जस्याः प्रभावमतुलं भगवानन्तो ब्रह्माहरश्च न हि वक्तु मलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नाशाय च शुभ भयस्य मतिं करोतु जा श्री स्वयं सुकृतिनां भवने स्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः सदा सतं कुलजन प्रभावस्य लज्जा तां त्वां नतः स्म परिपालय देवी विश्वं किं वर्णयाम तव रूप मचिन्त्यमेतत् किं चातिवीर्यमसुर क्षयकारी भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुर देवगणाधिकेषु हेतुः समस्त जगतं त्रिगुणापि दशै न ज्ञायसे हरिहरा दिभिरप्योपारा सर्वाश्रयाखिलमिदं जगदंशभूत् मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्त सुरता समुदीरणेन वृत्तिं प्रयाति सकलेषु मुखेषु देवी स्वहासि वै पितृगणस्य तृप्त्यतु रुचार्जसे त्वमत एव जोनिशोधाचो अजामुक्ति हेतुरविचिन्त्य महाव्रतात्व मभ्यसे शून्यकेन्द्रिय तत्त्वसारी मख्यार्थिभिर्मुनिभिरत समस्त दोषै विद्याशिषा भगवती परमाहि देवी शब्दात्मिका सुविमलर्जुसन्निधान मुद्गितरम्य पद पाठवतं च साम्नां देवी त्रयी भगवती भवभावनाय भारता च सर्वजगतं परमात्रिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गो भवो सागर नौर संगा आश्री कैट भारी हृदय ककुता दिवासा गौरी तुमेव शशि मौली कृत प्रतिष्ठा ईशस्वः सममलं परिपूर्ण चंद्र बिंबानुकारी कनकतमकान्ति कान्तं अत्युद्भुतं प्रहृत मातरुषा तथापि वक्त्रं विलक्ष्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटिकराळो मुज्यथ शङ्खसदृश छविजन्न सद्योः प्रणानमुवचो महिषस्तनतीव चित्रं त्यज्यगतिः कुपितं तकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसि कपवती कुलानि विज्ञातमेतो दधुनैव जदस्तमेतो नीतं बलं सुविपुलं महिषासुरस्य ते सम्मोता जनपदेषु धनानि तेषां जशंसीनो च सीदति धर्मवर्गः धन्यस्तेव निभृतात्मजभृत्यधारा यशं स्वाभ्युदयदा भवति प्रसन्ना
धर्म्याणि देवी सकलानि सदैव कर्म नित्याद्रुतं प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च तत भवति प्रसादा लोकत्रयपि फलदानं देवि तेन दुर्गे स्मृता हरसि भीतिमशजन्तोः स्वस्ति स्मृता मतिमतीव शुभं ददासि दारिद्र्य दुःख भय हारिणिका तुदन्या सर्वप्रकार करुणाय सदार्द्रोचिता हे विरहैर्जगदु पैते सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् संग्राम मृत्युमधिगम्य दीपं प्रयन्तु मोतुइति नूनमहितानो विनिहंसि देवी दृष्टैव किं न भवति प्रकरोति भस्म सर्वासुरा नरीषु यत्प्रहिणोषि शस्त्रं लकान प्रयन्तु रिपवःपि शस्त्रपुता इत्थं मतिर्भवति तेष्वपि तेऽति स्वाधि खड्गप्रभानिकर विस्फुरणैस्तथोग्रैः श्लाघ्रकान्तिनिवहेन दृशोऽसुराणां जन्नागोता विलयमं सुमदिन्दुखण्ड जज्ञानं तव विलकयतं तदेतत् दुर्वृतप्लुतशमनं तव देविश्रीणां रूपं तथैतदपि चिन्तमतुल्यमौनि वीर्यं च हन्तृहृतो देवपराक्रमाणां वैश्वोऽपि प्रकृति तैव दया त्वयेत्थम् केन पमा भवतु ते अस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारी पुत्रो चिते कृपा समर निष्ठुरता च दृष्ट्वा त्वयैव देवि वरदे भुवनत्रयोऽपि प्रत्यमेतदखिलं रिपुनाशनेन जातं त्वया समरमुद्धनित्यपि हत्वा आनीतादीवं रिपुगणभयमप्यपस्त अस्माकमुन्नतसुरारि भवं नमस्ते सुळेन पाहि न देवी पाहि खड्गेन चाम्बिके घण्टासनेन नः पाहि चापज्ञानेशनेन च प्राच्यां रक्ष प्रतीचं च चण्डिके रक्ष दक्षिणे ब्राह्मणात्मशूलस्य उत्तरस्यां तथेश्वरी सम्यानि जानि रूपाणि त्रैलोक्य विचरन्ति ते जानी चत्यर्थ घराणि तैरक्षस्मं तथा भुवं खड्गशूलगदादीनि जानि चास्त्राणि ते अम्बिके करपल्लव संगीनि तैरस्मान् रक्षो सर्वतः ऋषिरुवाच एवं स्तुता सुरैर्देवैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्ते श्रीरसैः हृदयैर्धूपैस्तु धूपिता तव प्रसादासम्मुखी समस्तान् प्रणतान् सुरान् देव्युवाच प्रियतां त्रिदशः सर्वे ददशतभिवाञ्छितं देवावचोः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते तदयं निहतः शत्रु रस्माकं महिषासुरः यदि चापि वरते अस्त्व यास्माकं महेश्वरी संस्मृता संस्थातो नन्द हिंसेथा परमापदः यश्चमत्यस्तवैरे विस्त्वं तस्य त्योम्लाननि तस्य वीतर्धि विभवैर्धनं दारादि सम्पदं दया स्वप्रसन्ना त्वं भवेता सर्वदाम्बिके ऋषिर्वाच इति प्रसारिता देवैः जगतर्थे तथात्मनः तथेत्युक्ता भद्रकाली बभुर्वन्तर्हितानुप इत्यर्थात् कथितं भूप सम्भूता सा तथा पुरा देवी देवो शरीरेभ्यो जगत्रयितैषिणी पुनश्च गौरीदेहस्सा समुद्भूता तथा भवत वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षाणाय च लोकानां देवानामुपकारिणी तत्क्षुणस्व मया ख्यातं तथा भवत कथयामि ते हिङ्वं श्री मार्कण्डेय पुराण सावनिकवनं तरे देवी महात्म्य शक्रादिस्तुतिर्नाम चतुर्थोऽन्तस्सो दीनि जगः ओम अस्य श्री उत्तरचरित्रस्य रुद्र ऋषि महासरस्वती देवता अनुष्ठाप छन्द हिमा शक्तिः धामरिबीजं सूर्यस्तत्त्वं साम्प्रदस्वरूपं
महासरस्वती प्रीत्यर्थे उत्तर चरित्र पाठे विनियोगो वं घंटा सुरहरानि शंखमुसळे चक्रं धनुः सायकं हस्ताब्दैर्दधति घ्रान्तविलसचि तं सौतुल्यप्रभां गौरी देहसमुद्भवान् त्रिजगतमाधारभूतां महा पूर्वामत्र सरस्वती मनुभजे शुम्भादि दैत्यार्दिनीम् ॐ क्लीं ऋषिर्वाच पुरा शुम्भो शुम्भाभ्या मसुराभ्यां सतीपतेः प्रलक्ष्यं यज्ञभागश्च भूतामोदबलाश्रयात् तावेव सूर्यतं तद्वदधिकारं तथैन्धवं कौबेर मथ जाम्यं च चक्रते वरुणस्य च तावेव पवनर्धिं च चक्रतु बह्निकर्म च ततदेव विनिधृता भ्रष्टराज्यपराजितः कृताधिकारास्त्रिदशस्तभ्यं सर्वे निराकृतः महासुराभ्यां तां देवीं संस्मरन्त पराजितां तयास्माकं वरदत्त तथा पत्रुस्मृताखिलः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नागेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां ततुष्टुवुः देवाऊचुः नमो देव्यै महादेव्यै शिवाय सततं नमः नमो प्रकृतिर् भद्रायै योता प्रणतः स्मोतम् रौद्राय नमो नित्याय गर्दै धात्रै नमो नमः ज्योत्स्नाय चेन्दूरुपन्यै सुखाय सततं नमः कल्याणै प्रणता बुद्ध्यै सिद्ध्यै कुर्म नमो नमः नैऋत्यै भूभृतां लक्ष्मै सर्वाण्यै ते नमो नमः दुर्गाय दुर्गापराय साराय सर्वकारिण्यै ख्यातै तथैव कृष्णाय धूम्नाय सततं नमः अति सौम्यातिरुद्राय नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठाय देवै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमयति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु ज्योतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु ज्योतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
इंद्रियाणामधिष्ठात्री भूतानां चाखलेषु जा भूतेषु सततं तस्यै व्याप्ति देव्यै नमो नमः चिति रूपेण च कृष्ण मे तद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरै पूर्वमभीष्ट संश्रया तथासुरं गृणोतिनेषु सेविता करोतु सा नो शुभहेतुरीश्वरी शुभानि भद्राणि भिहन्तु चापदः या सम्प्रतं च दतदैत्यतापितै रस्माभिरिषा च सुरै नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदभक्ति विनम्रमूर्तिभिः ऋषिर्वाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यर्जुक्तये जनभ्यानुपनन्दन सा ब्रवीतान् सुरान् सभ्रूर्वद्भिस्तूयते यत्र का शरीरकशतश्चस्या समुद्भूता ब्रवीच्छिवा तत्रं वै तत्क्रियते शुम्भदैत्यनिराकृतै देवै समते समरे निशुम्भेन पराजितै शरीरकशजतस्या पार्वत्यान्यसुताम्बिका कौशिकीति समस्तेषु ततलोकेषु गीयते तस्यां विनिर्गतायां तुङ्कृष्णा भूत्सापि पार्वती कालिकेति समख्याता हिमाचल कृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डमुण्डश्च भृत्यौ शुम्भय ताभ्यां शुम्भय चख्याततिभ सुमनोहराय काप्यास्ते स्त्री महाराज भाषयन्ति हिमाचलं नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं गायतं काप्यसौ देवी बृहतं चासुरेश्वर श्रीरत्नमति चार्पङ्गे दैत्ययन्ति स्वस्त्विषा सा तु तिष्ठति दैत्येन्द्र तान् भवान् द्रष्टुर्महति जानि रत्नानि मणयो उदास्वादिनी वै प्रभ त्रिलोक्यतु समस्तानि साम्प्रतं भवन्ति ते गृहे ऐरावतः सम्मानितगजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवाचैश्रवाहयः विमानं हंस संयुक्त मेत तिष्ठति तङ्गणे रत्नभूतमिहानितं लासीद्वेधसद्भुतं निधिरे सभापद्मं सम्मानित धनेश्वरात् इन्दिक्नजुनं ददौ चाब्धिर्मालमम्लान पङ्कजं चक्रन्तवर्णगहे कञ्चनस्रावि तिष्ठति तथायं स्यन्दनवरजः पुरोऽसीति प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरिषतया हुता पाशशैलरजस्य धातुस्तव परिग्रहे निशुम्भ स्याब्धिजातश्च समस्तरत्नजातयः वह्निरपि ददौ तुभ्यः मग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्यहुतानि ते त्रिरत्नवश कल्याणि त्वया कस्मान्न गृह्यते ऋषिर्वाच निशम्यतिपत शुम्भ स तदा चण्डमुण्डय देशयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनानुमं यथा चाभ्यति सम्प्रत्य तथा कर्यं त्वया लघु स तत्र गत्वा तत्रासे शैलदेशे अतिशोभने सा देवी तं ततः प्राह प्रकृणं मधुरे गिरादुतो वाच देवी दैत्येश्वरः शुम्भो त्रिलोक्य परमेश्वरः दूतः प्रेषितस्तेन तत्सकाशोऽम्यागतः अव्याहतज्ञ सर्वासु सदा देवजोनिषु निर्जिताखिलदैत्यारिः सजदाह स्मस्वतत मम त्रिलोक्यमखिलं मम देवावसानुगा यज्ञभागनहं सर्वानुपास्नामि पृथक् पृथक् त्रिलोक्यवरत्नानि मम वस्यान्यशेषतः तथैव गजरत्नं च श्रुत्वा देवेन्द्रवाहनम् क्षीरदमथनद्भुत मस्वरत्नं ममामरै उच्चैश्रवसंज्ञं तत्प्रणिपत्य समर्पितम् जानि चन्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मया वशोभने त्रिरत्नभूतां तां देवी लोकमन्यामहे वयं त्वमस्मानुपागच्छ यत रत्नभुज वयं मां वा मानुजं पापिनि शुम्भमुरविक्रमं भुजातं चन्द्रापङ्गि रत्नभूतासि वै जातः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिगृहात् एतद्विद्यास्मालच्य मत्परिगृहतं रजऋषिर्वाचो इति उक्ता सा तदा देवी गम्भीरन्तः स्मृता जगौ दुर्गा भगवती भद्रा वेदं धार्यते जगत् देवाचो सत्यमुक्तं त्वया नत्रो मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपति शुम्भ निशुम्भश्चापि तादृशः किं त्वत्र जत प्रज्ञातं मिथ्या तत्र्यते कथं
श्रूयतामृत्पभृत्वात् प्रतिज्ञा जागृता पुरा जमां जयति संग्रामे जमेदत्पञ्जपहति जमे प्रतिबललोके समे भक्ता भविष्यति तथा गच्छतु शुम्भद्र विशुम्भवभासुरः मां जित्वा किञ्चिरणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयि पङ्क्त्वं देवी ब्रूहि ममाग्रतः लक्ष्यकः पुमांस्तिष्ठे दग्रे शुम्भं शुम्भय अन्यसामपि दैत्यानं सर्वे देवानवैजुधि इष्टं त्रिशमुखा देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवास्तस्तु हृदयसं न संयुगे शुम्भादिनं कथं तेषां स्त्री प्रयास्यसि सम्मुखाम् सात्वं गच्छमि वक्ता पार्श्वं शुम्भं शुम्भय यसा कस्य निर्धूत गौरवमागमिष्यसि देवाच एवमेतदबलि शुम्भ शुम्भश्चाति विद्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सतं गच्छ मयक्तं ते यदेतत्तम सर्पमाद्रुतः तदा चुक्ष्या सुरेन्द्राय स च युक्तं करोतु तत् ॐ श्रीमार्कण्डेयपुराणे सामुनिके मनन्तरे देवी महात्म्य देव्या दूत संवाद नाम पंचमवन्तस्सोत् ओ ध्यानम् ॐ नागाधीश्वर विष्णुरं फणे फणतं सरुरत्नावळी भास्व देहलतं दिवाकरनिभां नेत्रत्रयोद्भासितम् माला कुंभकपानी रजकरां चंद्रार्धचूडां परां सर्वकेश्वर भैरवाङ्कुनलयन् पद्मावतीं चिन्तये वं ऋषिर्वाच इत्याकर्ण्यवच देव्याः सदूतमर्षपुरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यो माकर्ण्यासुरराट ततः सक्रोधः दैत्यानामधिपं धूम्रलोचनम् हे धूम्रलोचनासु त्वं ससैन्य परिवारितः तमानयबलाद् दृष्ट्वां यसाकर्षण विहोलां तत्तपरित्राणद कश्चित् यदि तिष्ठते अपरः सहन्तव्यमर वापि यक्ष गन्धर्व एव वा ऋषिर्वाच तनाज्ञप्तस्ततः शीघ्रं सदष्टधूम्रलोचनः द्रुतः षष्ठ्या सहस्राणा मसूराणां द्रुतं दजौ स दृष्ट्वा तं ततो देवीं तुहिनाचल संस्थितां दच्चै जगादच्चै प्रियाहिति मूलं शुम्भं शुम्भयो नो चेत्प्रीत्याद्य भवति मद्भर्तारमुपश्यति ततो बलान्वयाम्यसो केशाकर्षण विहुलां देवी उवाच दैत्योऽसुरेण प्रहित बलवान् बलसंवृतः बलान्नयसि मामेवं तत्किं ते करोम्यहं ऋषिर्वाच इत्युक्तः सभ्यधावता मसुरधूम्रलोचनः हुङ्कारेणैव तं भस्मसाचकाराम्बिका ततः अत क्रुधं महासन्न मसुरथम्बिका भवस्स सायकैस्तीक्ष्णैः तथा शक्ति परस्वब्धैः ततो धूत शटः कपत् कृत्वा नादं सुभैरवं पातासुरसेनयं सिंहदेव्या शुभवाहनः काश्चित्करप्रहरेण दैत्यानस्य न च परान् आक्रम्य चाधरणान्यान् सजघान महासुरान् कथञ्चित् पाटयमासो नखैकोष्ठानि केसरी तथा तळप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशिरस कृत्वास्तेन तथा परे पपौ च रुद्रं कष्टादन्यसां धृतकेसरः क्षणेन तदबलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च खेतं कृष्णं देवकेसरिणा ततः चुकापदैत्याधिपति शुम्भप्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा समानयतं लघु केशे स्वाकुस्य बद्ध्वा वा यदि वा संशयजुधि तदा शेषाजुधि सर्वैः रसूरैर्विनिहन्यताम् पश्याङ्घतयं दुष्टयं
सिंह च विनिपातिते शीघ्रमागम्यतं बद्ध्वा कृत्वा तामथाम्बिकामोऽं श्रीमार्कण्ड पुराण सवनिके मंतरे देवी महात्मे सम्मनुशुम्भो स्नानि धूम्र नूतन उद्धारो नामको षष्ठो वंकस्वोत् ध्यायं रत्नपीठे सुखकलपठितं शृणोतिं श्यामलाङ्गीं नास्तिकाघ्रिं सरजे शशिकलोदरां वल्लकीं वादयन्तीं कल्हारवधमलं नियमितबिळ सच्चलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रं मधुरमधुमदां चित्रोपद्भासी फलां वं ऋषिर्वाचो आज्ञप्तस्ते ततो दैत्यो चण्डमुण्डपुरगमः चतुरङ्गबलोपेता जजोरभ्युद्यता जुधा ददृशुस्ते ततो देवी विशधा संव्यवस्थितां सिंहस्य परिशोळेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तं समादातु मुद्यमं चक्ररुद्यतः आकृष्टो चापसीधा रास्तथन्य तत्पमा समीपगाः तत कपं चकारो चै रम्बिका तान्वेन् प्रति कपेन च स्यात्पदनं महसि वर्णमद्भूतदा भ्रुकुटीकुटिला तस्या ललाटफलकावृतं काळी कराळवदना विनिष्कम्तासिपासिनी विचित्र खट्टङ्गधरा नरमाला विभूषणा दापी चर्म पराधाना शुष्कमंसाति भैरवा अति विस्तारवदना जिह्वाललन भीषणा निमग्ना रक्तनयना नदापुरितद्यङ्मुखा सा वेगनाभिपतिता घातयन्ति महासुरान् सन्यतत्र सुरारीणा मभक्षयत तद्बलम् पार्निग्रहङ्कुशग्राही दधघण्टा समन्वितान् समादायिक हस्तेन मुख्यचिकेपवारणान् तथैव जधुं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रै दशनैश्च अर्पयन्त्यन्ति भैरवम् एकगं जग्राहकेशेषु ग्रीवायामथ चापरं पादेन क्रम्य चैवन्य मूरसन्नमपथयात् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरै मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्व मसुराणां दुरात्मनां ममर्दाभक्षय चान्यानं डांश्चाताडयत्तथा असिना निहता केचित् खट्टङ्गताडितः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डभिदुद्राव तं काळिमतिभीषणम् सरोवर्षैर्महाभीमै भीमाकिन्तं महासुरः साधयामास चक्रैश्च मुण्डक्षिप्तैः सहस्रशो तानि चक्राण्यनेकानि भीषमाणानि तन्मुखं बभूर्यथार्कबिम्बानि सुबाहुनि घनोदरं ततो जहासातिरुषा भीमं भैरवनादिनी काळीकराळवक्त्रन्त दुदर्श दशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमुधावत गृहीत्वा तस्य केशेषु शिरस्तेन छिन्नाच्छिनात् अथ मुण्डभ्यधावतं दृष्ट्वा चण्डग्निपातितं तमप्यपातय भूमौ सा खड्गाभिहतं रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डग्निपातितं मुण्डं च सुमहावीर्यं दिशभजे भयातुरं शिरश्चण्डस्य काळि च गृहीत्वा मुण्डमेव च प्राह प्रचण्डटहस्य मिश्रमभ्यत्य चण्डिकां मया तवात्रपहुतौ चण्डमुण्डौ महापशु युद्धयज्ञ स्वयं शुम्भं निशुम्भं च हनीशशिरश्रुवाच भवानी तौ ततौ दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच काळीं कल्याणी ललितं चण्डिका वचोः जस्मचण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यति वं श्रीमार्कण्ड पुराण सावर्णिके मनं तोरे देवी महात्मे चण्डमुण्ड उद्धार नाम सप्तमवन्तस्सोत् अरुणां करुणातरङ्गिताखिं धृतपाशङ्कुशबाणचापहस्तम् अणिमादिभिरावृतं मयूखैः
रहमित्यव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्य मुण्डे च विनिपातिते बहुलेषु च सन्न्यसु क्षयते स्वसुरेश्वरः तत कोपोपराधीन चेता शुम्भः प्रतापवान् उद्यगं सर्वसन्न्यनं दैत्यानामादिदेशः अद्य सर्वबलिर्दैत्यः षट्-षाशीतिरुदायुधः कम्बुनं चतुरशीति निर्जन्तु सुबलिर्भूतः कोटिवीर्याणि 50 कुलानि वै शतं कुलानि धूम्रणं निर्गच्छन्तु मम ज्ञया कालकात हृदावर्ज्यः कालके यथास्तस्तथासुरः युद्धाय सज्ज निर्जन्तु आज्ञया तुरिता मम इत्याज्ञाप्य सुरपतिः शुम्भभैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः अयं तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं यशोनै पूरयामास धरणी गगनान्तरं ततः सिंहमहानादो मतीव कृतवान् नृप घण्टासुनेन तन्नद मम्बिका च बृहय धनुर्जा सिंहघण्टानं नादापुरितद्यङ्मुखा नीनादिभीषणे काली जिज्ञविस्तारितानना तं निदानिनादो मुपसृत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंह तथा काली सुरसै परिवारितः एतस्मिन्नन्तरे भूप विनाशाय सुरदिशं भवायामरसिंहा नामोतिवीर्यबलान्वितः ब्रह्मेश गुह विष्णुनं तथेन्द्रस्य च शक्तयः शरीरेभ्य विनिष्क्रम्य तद्रूपैश्चण्डिकां जजुः यस्य देवस्य च द्रुपं तथा भूषणवाहनं तद्वदेवकी तच्छक्तिरसुरान् जद्धूमाजजु ध्वंसयुक्त विमानाग्रे साक्षात्सूत्रकमण्डलो आयाता ब्रह्मण शक्तिर्ब्रह्मणी सा विधीयते महेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिबल्या प्रप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना जद्धूमध्याजौ दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी शक्ति गरुडपरिसंस्थिता शङ्ख चक्रगदासङ्ग खड्गहस्ता द्युपादजौ यज्ञ बारहमतुल रूपजा बिभ्रतो हरेः शक्तिः सप्तजौ तत्र बारहिं बिभ्रति तनुं नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र छटाक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्री गजराज परिस्थिता प्राप्ता सहस्रनयना यथा शक्रसथैव सा तत परिवृतस्ताभिः ऋषानो देवशक्तिभिः हन्यन्तामसुरः शीघ्रं मम प्रत्यह चण्डिकां ततदेवा शरीरात्तु विनिष्कम्ताति भीषणा चण्डिका शक्तिरत्युग्रा शिवा सतनिनादिनी सा चाह धूम्रजटिल मीशानमपराजिता दूततं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयो ब्रूहि शुम्भं शुम्भं च दानवाभूतगर्वितौ यचान्यदानवस्तत्र युद्धाय समुपस्थितः त्रिलक्ष्यमिन्द्रलोभतं देवः सन्तु हविर्भुजः जूयं प्रयात पातलं यदि जीवितमीच्छत बलाबले पदार्थ चेदे भवन्त युद्धकाङ्क्षिणः तदा गच्छ तृप्तं तु मीच्छिवातिशिते नवः जत द्विनियुक्त दैत्यन तया देव्या शिवः स्वयं शिवदूतिति लोके अस्मिंस्ततः साक्षातिमागता ते अपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमर्षा पुरिता जग्मु यत्र कात्यायनी स्थिता ततः प्रथमे बवाग्रे सरस्वत्युष्टिवृष्टिभिः बवर्षुरुद्धतामस्यास्तं देवी मम रायारेः सा च तान् प्रहितां पान्नुनां चोळशक्तिपरस्वधन चिच्छेदनलयोद्ध्मातो धनुर्मुक्तेर्महेषुधि तस्याग्रतस्तथा काली शूलपाता विदारितान् खट्टङ्गपतितांश्चारिन् गर्भवती व्यचरतदा कमण्डलजलाक्षेपो वहत वीर्यान् हतौजसः ब्राह्मणी चाकर चतुर्न् जेन जेन स्मधावती महेश्वरी त्रिशूलेन तथा चक्र वैष्णवी दैत्यं जघान कौमारी तथा सत्यति कोपना इन्द्राकुली स्वपातेन शतशो दैत्यदानवः पेतुर्विदारितः पृथ्व्यां रुधिरौघ प्रवर्षिणः तुण्डप्रहार विध्वस्ता दंष्ट्राग्रक्षत वक्षसः वराहवत्यानि पतन् चक्र च विदारितः
नोखैर्विदारितं स्तन्यन भक्षन्ति महासुरन् नरसिंहे चचाराजौ नादापूर्ण दिगम्बरा चण्डाट्टहासशिरसुरः शिवदूत्यभिभूदूषितः पेतु पृथिव्यां पतितं स्तंश्चखदत्थसा तदा इति मातृगणं क्रुधं मर्दयन्तं महासुरान् दृष्टोभ्यो पैर्विविधैर्शूर्देवारिसैनिकः पलायनपरान् दृष्ट्वा दैत्यन् मातृगणार्दितान् जग्धुमभ्यजौ क्रुध रक्तबीजमहासुरः रक्त बिन्दुर्यदा भूमौ पतत्य सशरीरतः समुत्पतति मेदिन्यं तत्प्रमाणस्तदासुरः जुयुद्धे स्वगदापाणि दिन्द्ररक्तमहासुरः ततंश्चेन्द्रियसुवज्रेण रक्तबीजमुताडयत् कुलीसेन हतास्यासु बहुषु श्रावशोणितं समूतस्तु तथा दधास्तरूपास्तपरक्रमः जवन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जतस्तद्वज्रबलविक्रमः ते चापि जुजुधुस्तत्र पुरुषा रक्तसम्भवः समं मातृ विरत्युग्र शस्त्रपातति भीषणं पुनश्च वज्रपातेन क्षतमस्य शिरसदा बबाह रक्तं पुरुषस्ततजातः सहस्रश वैष्णवी समरचैन्यं चक्राभिजोघानः उदया ताडयामास ऐन्द्रितमुसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवै सहस्रश जगद्व्याप्तं तत्प्रमाणैर्महासूरैः शक्त्या जघान कौमारी वराही च तथासिना महेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वयवहनत पृथक् मातृः कपस्माविष्ट रक्तबीजमहासुरः तस्य हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपात वै रक्तौ घोस्तेन संचितसुरः तैश्चासुरासृक्सम्भूतैः रसुरैः सकलं जगत् व्याप्त मासि तथा देवी भयामाजगमुरुत्तमं तान् विसर्णान् दृष्ट्वा चण्डिका प्रहसत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मचस्त्रपदसम्भूतान् रक्तबिन्दुन् महासुरान् रक्तबिन्दुः प्रतिच्छ तं वक्त्रणानेन वेगिना भक्ष्यन्ति चरणी तदुत्पन्नान् महासुरान् एवमेव सख्यं दैत्यः क्षीण रक्तगमिष्यति भक्ष्यमाणस्त्वयश्चग्र न च ते पश्यन्ति च परे इत्युक्तं तथा देवी सुळेनाभिजगानं तं मुखेन कलिजगृहे रक्तबीजस्य शोणितं तत ओषावाजघानथ गदया तत्र चण्डिकं न च स्याव्यदानं चक्रे गदापातर्पिकामपि तस्य हतस्य धातु बहुसहस्रावशोणितं ततस्तत्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गताज्यस्य रक्तपातन् महासुरः तांश्चाखादत चामुण्डा पपौतस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिरुष्टिभिः जघान रक्तबीजं तं चामुण्डापितशोणितं सोपपात महापृष्ठे शस्त्रसङ्गसमाहतः निरक्तश्च महीपाल रक्तबीजमहासुरः ततस्ते हर्षमतुल मवापुस्त्रिदशानृप तेषां मातृगणजात ननर्ताशृङ्मदद्धतः ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मनन्त्रदेवी महात्म्ये रक्तबीज उद्धार नाम अष्टम वंतस्स